महिषमर्दिनी कवचम् अथ वक्ष्ये महेशाने कवचं सर्वकामदं यस्य प्रसादमासाद्य भवेत् साक्षात् सदाशिवः। ओंकारं पूर्वमुच्चार्य मन्त्रे मन्त्रस्य सिद्धये प्रपठेत् कवचं नित्यं मन्त्रवर्णस्य सिद्धये। विनियोगः ॐ महिषमर्दिन्याः कवचस्य भगवान् महाकाल ऋषेः अनुष्टुप् छन्दः आद्याशक्तिः महिषमर्दिनी देवता चतुर्वर्गफलाप्त्यर्थे। विनियोगः ॐ क्लीं पातु मस्तके देवे कामिने कामदायिने मकारे पातु मां देवे चक्षुर्युग्मं महेश्वरे हिकारे पातु वदने हिङ्गुलासुरनायिका शकारे पातु मां श्वेता जिह्वायां चापराजिता मकारे पातु मां देवे मर्दिने सुरनायिका दिकारे पातु मां देवे सावित्रे फलदायिनी निकारे पातु मां नित्या हृदये वासपार्श्वयोः नाभौ गुदे कंठे कर्णयोस्पृष्टयोस्तथा शिखायां कवचे पातु मुष्वजङ्घायुगे तथा सर्वाङ्गे पातु मां स्वाहा सर्वशक्ति समन्विता कामाद्या पातु मां स्वाहा सर्वाङ्गे पातु मर्दिने दशाक्षरी महाविद्या सर्वाङ्गे पातु मर्दिने मर्दिने पातु सततं मर्दिने रक्षयेत् सदा राजस्थाने तथा दुर्गे सिंहव्याघ्रभयादिषु श्मशाने प्रान्तरे दुर्गे नौकायां वह्निमध्यतः दुर्गा पातु सदा देवी आर्या पातु सदा शिवा प्रभा पातु महेशाने गगने पातु सर्वदा नन्दिनी पातु सततं मुद्रा पातु सदा मम कृत्तिका पातु सततमभया सर्वदावतु प्रभा पातु महामाया माया पातु सदा मम नन्दिनी पातु सततं सुप्रभा सर्वदावतु विजया पातु सर्वत्र दिव्यङ्गे नवशक्तयः शक्तयः पातु सततं मुद्रा पातु सदा मम जया पातु सदा सूक्ष्मा विशुद्धा पातु सर्वदा डाकिन्यः पातु सततं सिद्धा पातु सदा मम सर्वत्र सर्वदा पातु देवे महिषमर्दिने इति ते कवचं दिव्यं कथितं सर्वकामदं यत्र तत्र न वक्तव्यं गोपितव्यं प्रयत्ततः गोपितं सर्वतन्त्रेषु विश्वसारे प्रकाशितं सर्वत्र सुलभा विद्या कवचं दुर्लभं महत् शठाय भक्तिहीनाय निन्दकाय महेश्वरी न्यूनांगे यतिरिक्तांगे क्रूरे मिथ्यातिभाषिणे नस्तवं दर्शयेद्दिव्यं कवचं सुरदुर्लभं यत्र तत्र न वक्तव्यं शङ्करेण च भाषितं दत्त्वा तेभ्यो महेशाने नश्यन्ते सिद्धयः क्रमात् मन्त्रः पराङ्मुखा यान्ते शापं दत्त्वा सुदारुणम् अशुभं च भवेत् तस्य तस्माद् यत्नेन गोपयेत् घोरोचना कुकुमेन भोर्जपत्रे महेश्वरे लिखित्वा शुभयोगेन ब्राह्मेन्द्रे व्यद्रितो तथा आयुष्मत्सिद्धियोगे च बालवे कौलवेऽपि वा वाणिजे श्रवणायां च रेवत्यां वा पुनर्वसौ उत्तरात्रय योगेषु तथा पूर्वात्रयेषु च अश्विन्यां वाथ रोहिण्यां तृतीया नवमी तिथौ अष्टम्यां वा चतुर्दश्यां
षष्ट्यां वा पञ्चमी तिथौ अमायां वा पूर्णिमायां निशायां प्रान्तरे तथा एकलिङ्गे श्मशाने च शून्यागारे शिवालये गुरुणां वैष्णवैर्वापि स्वयंभू कुसुमैस्तथा शुक्लैर्वा रक्तचन्दनैरक्तसंयुतैः शवाङ्गारचिता वस्त्रे लिखित्वा धारयेत् पुनः तस्य सर्वार्थसिद्धे स्यात् शङ्करेणैव भाषितं कुमारीं पूजयित्वा च देवी सूक्तं निवेद्य च पठित्वा पूजयेद्विप्रान् धनवान् वेदपारगान् आखेटकमुपाख्यानं कुमार्यैवादिनत्रयं तदा धरेन्महारक्षां कवचं सर्वकामदं नादयो व्याधयस्तस्य दुःखशोकैर्भयं क्वचित् वादे मूको भवेद्दृष्ट्वा राजा च सेवकायते मासमेकं पठेद्यस्तु प्रत्यहं नियतः शुचिः दिवा भवेद्भविष्यासे रात्रौ शक्तिपरायणः षट्सहस्रप्रमाणेन प्रत्यहं प्रजपेत् सदा षण्मासैर्वा त्रिभिर्मासैर्विद्धरो भवते ध्रुवम् अपुत्रो लभते पुत्रं निर्धनो धनमाप्नुयात् अरोगे बलवांश्चैव राजा तादासतामियात् रजस्वलाभगे नित्यं जपेद्विद्यां समाहितः एवं यः कुरुते धीमान् स एवं शेषदाशिवः इति विश्वसारतन्त्रे महिषमर्दिन्यां कवचम्